आनन्दमनिस्परं वेदान्तवेद्यं सकलादवैद्यं दया सुधासिन्धुरनन्तरूपं श्रेयाज्ञवैज्ञं परिपूर्णचन्द्रं श्रीमद्गुरो नित्यमहं नमामि। गणनाथः सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवाणि प्रवर्तते। वन्दे श्री शारदां देवी विष्णाधि पञ्चदेवताः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं वेदः शिव शिवो वेदो वेदध्यायि सदाशिव तस्मान्नित्यप्रयुक्तेन वेद एव सदा पठेत्। हरेः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रिय।